श्री गुरुभ्यो नमः। हरिः ओम्। यजमानस्य श्रीवत्सगोत्रोद्भवस्य गौरीशङ्करनामधेयस्य जन्मनक्षत्रस्य पुष्यमी नक्षत्रजातस्य धर्मपत्न्याः श्रीदेवी नामधेयवत्याः पूर्वभङ्गनी नक्षत्रजातायाः सहकुटुम्बानाम् आरोग्यता सिद्ध्यर्थम् कुमारस्य श्रीवत्सगोत्रोद्भवस्य नागराघवेन्द्र शर्मा यशस्वी नामधेयस्य ज्येष्ठा नक्षत्रजातस्य द्वितीयकुमारस्य वेङ्कटनाग विश्वसाई तेजस्वी नामधेयस्य चित्ता नक्षत्रजातस्य कुमार्याः नागश्रावणी नामधेयवत्याः भरणी नक्षत्रजातस्य आरोग्यता फलसिद्ध्यर्थम् यजमानस्य गौरीशङ्कर जन्मदिन महोत्सवाङ्गत्वेन वेदपुरुष अनुग्रह प्रसाद सिद्ध्यर्थम् आयुष्य सूक्त पारायणं करिष्ये। ओम आयुष्ये विश्वतो गणभयमन्यर्वरेण्यः पुनस्ते प्राणाय विवराय क्ष्मगुं सुवामिते आयुर्दाग्ने हरिषदृशानो घृतप्रदेगो घृतयो निवेदे रतं भेत्वा मधुरारुगव्यं पितेव पुत्रमभिरक्षतादिमम् यो ब्रह्मा ब्रह्मोद्यः प्राणेश्वर बुद्धिवासा ईशानो देवः समायर्दधातु तस्मै तुहोमि अविजागृतेन विभ्राजमानः शरीरस्य मध्याद्रोजमानो घर्मरुचिर्य आगात् समृत्युवाशातमनुद्य घोरामिहायुषेणो घृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मवत्येषु गर्भं यमादधात् पुरुलोभं जयन्तम् सुवर्णरं भद्रमर्कमर्चं तमायुषेण ध्यायामो घृतेन श्रीलक्ष्मीमौपदामम्बिकां वां शीन्द्रयामिन्द्रसेनेच्युताहो तां विद्यां ब्रह्मयोनिगोचरोपाविहायुषेण तर्पयामो घृतेन दाक्षायिण्यः सर्वयोन्यस्य योन्यः सहस्रो विश्वरूपाविरूपाः ससो नवः सपदयस्य योऽध्याभिहायुषेणो घृतमिदं द्विषन्ताम् दिव्यागणा बहुरूपाः पुराणा आयुष्यतो न प्रमथ्यन्तु वीरान् तेभ्यो शुभोऽनु बहुधा कृतेन मानप्रजाकुर्वीर्योमातवीरान् वेगः पुरस्ताद्यैदं बभूवयतोपभूव भवनस्य गोपाः यमभ्येति भुवनपुंसां नराये समाहविघ्नमनायुषेत्तदेवः असोन् रुद्राणाधिक्यान् साध्यान् प्रभोन्यक्षां गन्धर्वागुष्टयोगश्च विश्वान् मृगोन् सत्तागुष्टाङ्गिरसार्थ सर्वान् मृगोन्हत्वा स्वायुष्यमिहयाम शश्वत विष्णोत्तन्नामन्दमश्यर्म यच्छतहन्त्या प्रते धारामधुष्टुभौत्सन्तुह्रते रक्षितम् शतमानं भवति शतायुः पुरुषस्य केन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। जन्मदिनमुहूर्त शुभमुहूर्तो अस्तु आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु देवतानुग्रह प्रसाद सिद्धिरस्तु शुभं भूयात्। प्रथमं जायमानः पुष्यं नक्षत्रमभितं बभूव श्रेष्ठो देवानां पुनः जिष्णुः निषाद सर्वाभयन्नो अस्तु इष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपादपश्चात् आधे कान्वेषो भयं कुरुताम् सुवीर्यस्य पदयस्याः
देवता अनुग्रह प्रसाद सिद्धिरस्तु